अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः केशव नारायण माधव गोविन्द विष्णो मधुसूदन त्रिविक्रम वामन श्रीधर हृषीकेश पद्मनाभ दामोदर शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरे भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् आत् ओमापोज्योतिरसो मृतम् ब्रह्म भोर्भुवः सुवरोम् ममोपात्त समस्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् सायं सन्ध्याम् उपासिष्ये ॐ श्रीकेशवाय नमः आपोहिष्ठामयो भुवः तान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमोरसः तस्य उशतीरिव मातरः तस्मा अरङ्गमामवः यस्य क्षयाय आपो जनयथा च नः ओम् भोर्भुवः सुवः अग्निश्च मामन्युश्च मन्युपतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यदह्ना पापमकारुषम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्ण्या अहस्तदवलुम्पतु यत्किञ्चदुरितम् मयि इदमहम् माममृतयो नौ सत्ये ज्योतिषजुः मि स्वाहा अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः केशव नारायण माधव गोविन्द विष्णो मधुसूदन त्रिविक्रम वामन श्रीधर हृषिकेश पद्मनाभ दामोदर दधिक्रावण्णो अकारिशम् जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत् प्रण आयोगुंशितारिषत् आपोहिष्ठामयो भुवः तान ऊर्जे दधातना महेरणाय चक्षसे योगशिवतमोरसः तस्य भाजयते हनः उशतेरिव मातरः तस्मा अरङ्गमामवः मा यस्य क्षयाय जिन्वथा आपो जनयथा च नः तत्सवितुर्वरे एण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भोर्भुवस्सुवः तत्सवितुर्वरे एण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् आत् ॐ भोर्भुवस्सुवः तत्सवितुर्वरे एण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूः ॐ भुवः ओगुं सुवः ॐ महः ॐ जनः ॐ तपः ओगुं सत्यम् ॐ तत्सवितुर्वरे भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापूज्योतीरसोऽमृतम् ब्रह्मभोर्भुवः सुवरोम् ममोपात्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् प्रातःसन्ध्या कालातीतप्रायश्चित्त अर्घ्यप्रदानम् करिष्ये ॐ भूर्भुवस्सु वः तत्सवितुर्वरे भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः असावादित्यो ब्रह्मा ब्रह्मैवाहमस्मि अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः केशव नारायण माधव गोविन्द विष्णो मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर आदित्यं तर्पयामि सोमं तर्पयामि अङ्गारकं तर्पयामि बुधं तर्पयामि बृहस्पतिं तर्पयामि शुक्रं तर्पयामि शनैश्चरं तर्पयामि राहुं तर्पयामि केतुं तर्पयामि केशवं तर्पयामि नारायणं तर्पयामि माधवं तर्पयामि गोविन्दं तर्पयामि विष्णुं तर्पयामि मधुसूदनं तर्पयामि त्रिविक्रमं तर्पयामि वामनं तर्पयामि श्रीधरं तर्पयामि हृषिकेशं तर्पयामि पद्मनाभं तर्पयामि दामोदरं तर्पयामि ॐ अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः केशव नारायण माधव गोविन्द विष्णो मधुसूदन त्रिविक्रम वामन श्रीधर हृषिकेश पद्मनाभ दामोदर शुक्लाम्बरधरं विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये ओम्भूः ओम्भुवः ओगुं सुवः ॐ ओम महः ओम् जनः ॐ ओम तपः ओगुं सत्यम् ओम् तत्सवितुर्वरे भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतम् ब्रह्म भोर्भुवः सुवरोम् ममोपात्त समस्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् सायं सन्ध्या गायत्री महामन्त्रजपम् करिष्ये प्रणवस्य ऋषिर्ब्रह्मा देवी गायत्री छन्दः परमात्मा देवता भूरादि सप्त व्याहृतीनाम् अत्रि भृगु कुत्स वसिष्ठ गौतम काश्यप आङ्गीरसऋषयः गायत्री उष्णिक् अनुष्टुप् बृहती पङ्क्ति तुष्टुप् जगत्यच्छन्दांसि अग्नि वायु अर्क वागीश वरुण इन्द्र विश्वे देवा देवताः ओम्भूः ओम्भुवः ओगुंसुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरे भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतम् ब्रह्मभोर्भुवःसुवरो आयात्विति अनुवाकस्य वामदेव ऋषिः अनुष्टुप्छन्दः गायत्री देवता आयातु वरदा देवी अक्षरं ब्रह्म संमितम् गायत्री ईं मातेदं ब्रह्मजुषस्वनः ओजोसि सहोऽसि बलमसि भ्राजोऽसि देवानां नामासि विश्वमसि विश्वायुः सर्वमसि सर्वायुरभिभूरों गायत्रीमावाहयामि सावित्री सरस्वतीमावाहयामि सावित्र्या ऋषिर्विश्वामित्रः निजिर्गायत्री छन्दः सविता देवता ॐ भूर्भुवस्सुवः तत्सवितुर्वरे एण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरे एण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरे एण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरे एण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् आत् ॐ भूर्भुवस्सुवः तत्सवितुर्वरे भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् आत् ॐ भूर्भुवस्सुवः तत्सवितुर्वरे एण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओ भूः ओम्भुवः ओगुं सुवः ॐ महः ॐ जनः ॐ तपः धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतीरसोऽमृतं सायं सन्ध्या गायत्री उपस्थानं करिष्ये उत्तमे शिखरे देवी भूम्यां पर्वतमूर्धनी ब्राह्मणे एभ्यो ह्यनुज्ञानं गच्छ देवि यथा सुखम् इमं मे च मृडया तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशा आस्ते यजमानो हविद्भिः अहेडमानो वरुणे अभोद्ध्युरुषकम् समान आयुप्रमोषीः यच्चिद्धिते विशो यथा प्रदेव मिनीमसिद्य विद्यवी यत्किञ्चेदं वरुणदैव्ये जनेऽभिद्रोहम् मनुष्या आश्चरामसि अचित्ती यत्तव धर्मायुयोऽपि ममानस्तस्मादेन सो देवरीरिशः हितवासो यद्विपूर्णदीवि यद्वाघा सत्यमुतयन्न विद्म सर्वाताविश्यशिथिरेव देवाथा ते स्यामवरुणप्रियासः सन्ध्यायै नमः सावित्र्यै नमः गायत्र्यै नमः सरस्वत्यै नमः सर्वाभ्यो देवताभ्यो नमो नमः कामोकारशीन् मन्युरकार्षीन् नमो नमः अभिवादये वैश्वामित्र आघमर्शन कौशिक त्रयर्शेय प्रवरान्वित कौशिकगोत्रः आपस्तम्बसूत्रः यजुःशाखाध्यायी श्रीकृष्णशर्मा नामाहम् अस्मि भोः प्रतीच्यै दिशे नमः उदीच्यै दिशे नमः प्राच्यै दिशे नमः दक्षिणायै दिशे नमः ऊर्ध्वाय नमः अधराय नमः अन्तरिक्षाय नमः भूम्यै नमः ब्रह्मणे नमः विष्णवे नमः मृत्यवे नमः यमाय नमः यमाय धर्मराजाय मृत्यवेचान्तकाय च चा। वैवस्वताय कालाय सर्वभूतक्षयाय च औदुम्बराय दघ्नाय नीलाय परमेष्ठिने वृकोदराय चित्राय चित्रगुप्ताय वै नमः चित्रगुप्ताय वै नम ॐ नम इति नर्मदायै नमः प्रातः नर्मदायै नमो निशी नमोऽस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः अपसर्पसर्पभद्रं ते दूरम् गच्छमः जनमे जयस्य यज्ञां ते अस्तीकवचनं स्मरन् जरत्कारोर्जरत्कार्वाम् समुत्पन्नो महायशाः अस्त्येकः सत्यसन्धो माम् पन्नगेभ्योऽभिरक्षतु पन्नगेभ्योऽभिरक्षत्वो पन्नगेभ्यो इति ऋतकम् सत्यम् परम् ब्रह्मपुरुषम् कृष्णपिङ्गळम् ऊर्ध्वरे ऊर्ध्वरेतं विरूपाक्षम् विश्वरूपाय वै नमः विश्वरूपाय वै नम ॐ नम नमः सवित्रे जगदे गचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमया यत्त्रिगुणात्मधारिणे विरिञ्चि नारायणशङ्करात्मने हेयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटीहारी हिरण्मयवपुः धृतशङ्खचक्रः शङ्खचक्रगदापाणे द्वारका निलयाच्युता गोविन्दपुण्डरीकाक्षरक्षमाम् शरणागतम् आकाशात् पतितम् तोयम् यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवम् प्रति गच्छति केशवम् प्रति गच्छत्योम् नम इति कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः केशव नारायण माधव गोविन्द विष्णो मधुसूदन त्रिविक्रम वामन श्रीधर हृषीकेश पद्मनाभ दामोदर अद्यानो देवसवितः प्रजावत्सा वी सौभगं परा विश्वानि देवसवितर्दुरितानि परासु वा यद्भद्रं तन्म आसु वा